संस्कृत महिमा गानम् अस्ति शब्द प्रयोग विज्ञानम्। पठ संस्कृतं त्वं लेख संस्कृतं वद संस्कृतं भो शृणु संस्कृतम्। पठ भो बाल त्वं संस्कृतं राम गोपाल वद संस्कृतम्। गच्छति काल लिख संस्कृतं हे वेदपाल शृणु संस्कृतम्। पठ संस्कृतं त्वं लिख संस्कृतं वद संस्कृतं भो शृणु संस्कृतम्। अविद्या जंजाल त्यज विकृतं संसार सार जीवनमृतम्। पठ संस्कृतं त्वं लिख संस्कृतं वद संस्कृतं भो शृणु संस्कृतम्। प्रथमं कुरु त्वं गुरवे नमः उच्चारय त्वं गयाननमः। एक द्वौ त्रि चत्वार वेदा धर्मस्य आधार। पंच षट् सप्त अष्टौ गुणा नवदश लक्षणं धर्मसारः। एकादश रुद्रा द्वादशादित्या वैदिक देवानां परिवारा। पठ संस्कृतं त्वं लिख संस्कृतं वद संस्कृतं भो शृणु संस्कृतम्। वर्णमाला अस्ति प्रयोगं कुरु बारम्बारोपयोगं कुरु। अकारादि क्रमशः गानं कुरु संस्कृतवाक्यानां प्रज्ञानं कुरु। अग्नि अस्ति उद्बोधय आर्यः अस्ति सत्यं वद। इक्षुदण्ड अस्ति चोषय त्वम् ईश्वर अस्ति पोषय तम्। उष्ट्रः अस्ति आरोहतम् ऊष्मा अस्ति व्यजनं कुरु। एडका अस्ति दोहयताम् ऐरावत अस्ति कुरु दर्शनम्। ओंकार अस्ति कुरु जपम् औदार्य अस्ति गुरुं नमः।
अंगार अस्ति देहं तप अहकार अस्ति अहः कुरु कक्षायामस्ति संस्कृतं पठ कार्यः अस्ति विद्यां लभ खड्गः अस्ति कर्तय त्वम् खाद्यः अस्ति खादय त्वम् गजः अस्ति नमन कुरु गायक अस्ति गानं कुरु घन अस्ति कुरु वर्षणं घाट अस्ति स्नानं कुरु चटका अस्ति धान्यं देहि चातकः अस्ति वर्षां कुरु छटा अस्ति शोभयतं छागः अस्ति दानं कुरु जटिल अस्ति कुरु मुण्डनं जार अस्ति जागृहीत्वं झषः अस्ति मत्स्यं ग्रह झागः अस्ति प्रक्षालय टका अस्ति गच्छ आपणं टाट अस्ति उपविश त्वं ठग अस्ति न वञ्चक ठाठ अस्ति सुखं कुरु डमरु अस्ति नादय त्वं डाकू अस्ति मारयतम् ढक्का अस्ति बाधयतं ढाका अस्ति तत्र गच्छ तस्कर अस्ति न चोरय तापसः अस्ति तपं तप थल अस्ति वेदिं कुरु थाल अस्ति परिवेशय दयालु अस्ति दयां कुरु दामाद अस्ति सेवां कुरु धनिक अस्ति देहि धनं धानुकः अस्ति भ्राष्ट्रं भज नरकः अस्ति दुःखं तर नारद अस्ति भक्तिं कुरु पत्रम् अस्ति कलशे धर पात्रम् अस्ति जलं भर फलम् अस्ति खादय त्वं फाल्गुन अस्ति गुरुनर्तनं बकः अस्ति ध्यानं धर बालः अस्ति ज्ञानं वर भगतः अस्ति
भगत अस्ति भजनं कुरु भारत अस्ति जयं कुरु मकरः अस्ति गच्छ दूरं मासः अस्ति कालं जप यज्ञः अस्ति स्वाहां कुरु यागः अस्ति हवनं कुरु रजकः अस्ति स्वच्छं कुरु रागः अस्ति गागीतम् लग्नः अस्ति विवाहं कुरु लाभः अस्ति व्यापारं कुरु पनिता अस्ति प्रेमं कुरु वानरः अस्ति खेलं कुरु सखा अस्ति मित्रता कुरु सागरः अस्ति मज्जनं कुरु षष्ठः अस्ति सप्तमो भव षाडः अस्ति आषाढ भव शरीरः अस्ति बलिष्ठं कुरु शास्त्रः अस्ति अध्ययनं कुरु अयः अस्ति धावयतं हानिः अस्ति त्यज लाभम् क्षत्रियः अस्ति युद्धं कुरु क्षात्रक अस्ति मलं जहि क्षत्रिय अस्ति कुरु युद्धं शालक अस्ति मलं जहि प्रयता अस्ति कुरु प्रार्थना त्रस्तः अस्ति कुरु प्रार्थना त्राता अस्ति कुरु रक्षणम् ज्ञेयम् अस्ति ईश ब्रह्मा ज्ञानम् अस्ति परं ब्रह्मा ज्ञानम् अस्ति परं ब्रह्मा कुरु प्रथमं त्वं गुरवे नमः उच्चारय त्वं गौयण नमः जय श्री राम वद हे बाला गोविन्दं जप गोपाला रट रामायण सायंकाला गा गीतां वेद प्रातःकाला उपनिषदं शृणु महिपाला विद्यां दुह भव त्वं ग्वाला पठतु संस्कृतं विश्वबाला धारयतु कंठे वर्णमाला धारयतु कंठे वर्णमाला धारयतु कंठे वर्णमाला ओंकारं
बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। पठ संस्कृतं भो वद संस्कृतं लिख संस्कृतं भो शृणु संस्कृतं। पठ संस्कृतं भो वद संस्कृतं लिख संस्कृतं भो वद संस्कृतं। ओ